अथ द्वितीयः सर्गः। ससागरमनादृश्यमतिक्रम्य महाबलः त्रिकूटस्य तटे लङ्काम् स्थितः स्वस्थो ददर्शः। तः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्ततस्तत्र बभौ पुष्पमयो हरिः। योजनानाम् शतम् श्रीमांस्तीर्त्वाप्युत्तमविक्रमः अनिश्वसन् कपिस्तत्र नग्लानिमधिगच्छति। शतान्यहम् योजनानाम् क्रमेयम् सुबहून्यपि किम् पुनः सागरस्यान्तम् सङ्ख्यातम् शतयोजनम्। स तु वीर्यवताम् श्रेष्ठः प्लवतामपि चोत्तमः जगाम वेगवान् लङ्काम् लङ्घयित्वा महोदधिम्। शाद्वलानि च नीलानि गन्धवन्ति वनानि च मधुमन्ति च मध्येन जगामनगवन्ति च। शैलांश्च तरुसञ्छन्नान् वनराजीश्च पुष्पिताः अभिचक्राम तेजस्वी हनूमान् प्लवगर्षभः। स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च सनगाग्रे स्थिताम् लङ्काम् ददर्श पवनात्मजः। सरलान् कर्णिकारांश्च खर्जूरांश्च सुपुष्पितान् प्रियालान् मुचुलिन्दांश्च कुटजान् केतकानपि प्रियङ्गून् गन्धपूर्णांश्च नीपान् सप्तच्छदांस्तथा असनान् कोविदारांश्च करवीरांश्च पुष्पितान् पुष्पभारनिबद्धांश्च तथा मुकुलितानपि पादपान् विहगाकीर्णान् पवनाधूतमस्तकान् हंसकारण्डवाकीर्णा वापीः पद्मोत्पलावृताः। आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान् सन्ततान् विविधैर्वृक्षैः सर्वर्तुफलपुष्पितैः। उद्यानानि च रम्याणि ददर्श कपिकुञ्जरः। समासाद्य च लक्ष्मीवान् लङ्काम् रावणपालिताम् परिखाभिः सपद्माभिः स्वोत्पलाभिरलङ्कृताम्। सीतापहरणात्तेन रावणेन सुरक्षिता समन्ताद्विचरद्भिश्च राक्षसैरुग्रधन्वभिः। काञ्चनेनावृताम् रम्याम् प्राकारेण महापुरीम् गृहैश्च गिरिसङ्काशैः शारदाम्बुदसन्निभैः। पाण्डुराभिः प्रतोलीभिरुच्चाभिरभिसंवृताम् अट्टालकशताकीर्णाम् पताकाध्वजशोभिताम् तोरणैः काञ्चनैर्दिव्यैर्लतापङ्क्तिविराजितैः। ददर्श हनुमान् लङ्काम् देवो देवपुरीमिव गिरिमूर्ध्नि स्थितान् लङ्काम् पाण्डुरैर्भवनैः शुभैः। ददर्श स कपिः श्रीमान् पुरीमाकाशगामिव पालिताम् राक्षसेन्द्रेण निर्मिताम् विश्वकर्मणा प्लवमानामिवाकाशे ददर्श हनुमान् कपिः। वप्रप्राकारजघनाम् विपुलाम् भुवनाम्बराम् शतघ्नीशूलकेशान्तामट्टालकावतंसकाम् मनसेव कृताम् लङ्काम् निर्मिताम् विश्वकर्मणा। द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासनिलयप्रख्यमालिखन्तमिवाम्बरम् ध्रियमाणमिवाकाशमुच्छ्रितैर्भवनोत्तमैः। सम्पूर्णा राक्षसैर्घोरैर्नागैर्भोगवतीमिव अचिन्त्याम् सुकृताम् स्पष्टाम् कुबेराध्युषिताम् पुरा दंष्ट्राभिर्बहुभिः शूरैः शूलपट्टिशपाणिभिः रक्षिताम् राक्षसैर्घोरैर्गुहावाशीविषैरिव। तस्याश्च महतीम् गुप्तिम् सागरम् च निरीक्ष्य सः रावणम् च रिपुम् घोरम् चिन्तयामास वानरः। आगत्यापीह हरयो भविष्यन्ति निरर्थकाः न हि युद्धेन वै लङ्का शक्या जेतुम् सुरैरपि। इमाम् त्वविषमाम् लङ्काम् दुर्गाम् रावणपालिताम् प्राप्यापि सुमहाबाहुः किम् करिष्यति राघवः। अवकाशो न साम्नस्तु राक्षसेष्वभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते। चतुर्नामेव हि गतिर्वानराणाम् तरस्विनाम् वालिपुत्रस्य नीलस्य मम राज्ञश्च धीमतः। यावज्जानामि वैदेहीम् यदि जीवति वा न वा
तत्रैव चिन्तयिष्यामि दृष्ट्वा ताम् जनकात्मजाम्। ततः स चिन्तयामास मुहूर्तम् कपिकुञ्जरः। गिरेः शृङ्गे स्थितस्तस्मिन् रामस्याभ्युदयम् ततः। अनेन रूपेण मया न शक्या रक्षसाम् पुरी। प्रवेष्टुम् राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः। महौजसो महावीर्या बलवन्तश्च राक्षसाः। वञ्चनीया मया सर्वे जानकीम् परिमार्गता। लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया। प्राप्तकालम् प्रवेष्टुम् मे कृत्यम् साधयितुम् महत्। ताम् पुरीम् तादृशीम् दृष्ट्वा दुराधर्षाम् सुरासुरैः। हनूमांश्चिन्तयामास विनिश्वस्य मुहुर्मुहुः। केनोपायेन पश्येयम् मैथिलीम् जनकात्मजाम्। अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना। न विनश्येत् कथम् कार्यम् रामस्य विदितात्मनः। एकामेकस्तु पश्येयम् रहिते जनकात्मजाम्। भूताश्चार्था विनश्यन्ति देशकालविरोधिताः। विक्लवम् दूतमासाद्य तमः सूर्योदये यथा। अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते। घातयन्तीह कार्याणि दूताः पण्डितमानिनः। न विनश्येत् कथम् कार्यम् वैक्लव्यम् न कथम् भवेत्। लङ्घनम् च समुद्रस्य कथम् नु न भवेद्वृथा। मयि दृष्टे तु रक्षोभिरामस्य विदितात्मनः। भवेद्व्यर्थमिदम् कार्यम् रावणानर्थमिच्छतः। न हि शक्यम् क्वचित् स्थातुमविज्ञातेन राक्षसैः। अपि राक्षसरूपेण किमुतान्येन केनचित्। वायुरप्यत्र नाज्ञातश्चरेदिति मतिर्मम। न ह्यत्राविदितम् किञ्चिद्रक्षसाम् भीमकर्मणा। इहाहम् यदि तिष्ठामि स्वेन रूपेण संवृतः। विनाशमुपयास्यामि भर्तुरर्थश्च हास्यति। तदहम् स्वेन रूपेण रजन्याम् ह्रस्वताम् गतः। लङ्कामभिपतिष्यामि राघवस्यार्थसिद्धये। रावणस्य पुरीम् रात्रौ प्रविश्य सुदुरासदाम्। प्रविश्य भवनम् सर्वम् द्रक्ष्यामि जनकात्मजाम्। इति निश्चित्य हनुमान् सूर्यस्यास्तमयम् कपिः। आचकाङ्क्षे तदा वीरो वैदेह्यादर्शनोत्सुकः। सूर्ये चास्तम् गते रात्रौ देहम् संक्षिप्य मारुतिः। वृषदंशकमात्रोऽथ बभूवाद्भुतदर्शनः। प्रदोषकाले हनुमांस्तूर्णमुत्पत्य वीर्यवान्। प्रविवेश पुरीम् रम्याम् प्रविभक्तमहापथाम्। प्रासादमाला वितताम् स्तम्भैः काञ्चनसन्निभैः। शातकुम्भनिभैर्जालैर्गन्धर्वनगरोपमाम्। सप्तभौमाष्टभौमैश्च सददर्श महापुरीम्। तलैः स्फटिकसङ्कीर्णैः कार्तस्वरविभूषितैः। वैदूर्यमणिचित्रैश्च मुक्ताजालविभूषितैः। तैस्तैः शुशुभिरेतानि भवनान्यत्र रक्षसाम्। काञ्चनानि विचित्राणि तोरणानि च रक्षसाम्। लङ्कामुद्योतयामासुः सर्वतः समलङ्कृताम्। अचिन्त्यामद्भुताकाराम् दृष्ट्वा लङ्काम् महाकपिः। आसीद्विषण्णो हृष्टश्च वैदेह्यादर्शनोत्सुकः। स पाण्डुराविद्धविमानमालिनीम् महार्हजाम्बूलदजालतोरणाम्। यशस्विनीम् रावणबाहुपालिताम् क्षपाचरैर्भीमबलैः सुपालिताम्। चन्द्रोऽपि साचिव्यमिवास्य कुर्वंस्तारागणैर्मध्यगतो विराजन्। ज्योत्स्नावितानेन वितत्य लोकानुत्तिष्ठतेनेकसहस्ररश्मिः। शङ्खप्रभम् क्षीरमृणालवर्णमुद्गच्छमानम् व्यवभासमानम्। ददर्श चन्द्रम् स कपिप्रवीरः पोप्लूयमानम् सरसीवहंसम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 2. सर्गः।